उर्वारुकमिव वन्दनामृत्योर्मोक्षीयमामृतात् भवानी शंकराभ्याम शुद्धो दक्षिणानान्ते तदिष्णानं संतोषमद्भुता मधुरम्ब सजीवधानी तम मया देव स्नानार्थं क्रियतां भवानी शंकराभ्याम नमः तदिष्णानं समर्पयामि तदिष्णानान्तपुनः शुद्धो दक्षिणानं ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनाम् मृत्योर्मोक्षीयमामृतात् नवनीत समुद्बोधनं सर्वसन्तोषकारकं कर्तुं तुभ्यं प्रक्ष्यामि स्नानार्थं क्रियतां भवानी शंकराभ्यां नमः कृतस्नानं समर्पयामि घृतस्नानान्तपुनः शुद्धो दक्षिणानं ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनाम् मृत्योर्मोक्षीयमामृतात् दिव्य पुष्पे समुद्भूतं सर्वगुणसमन्वितं मधुरं मधुरामाढ्यं स्नानार्थं गृह्यतां भवानी शंकराभ्यां नमः मधुस्नानं समर्पयामि मधुस्नानान्तपुनः शुद्धो दक्षिणानं ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनाम् मृत्योर्मोक्षीयमामृतात् इक्षुसार समुद्भूता सकरा पुष्टिकारकामलापहारका दिव्यां स्नानार्थं गृह्यतां भवानी शंकराभ्यां नमः शर्करा स्नानं समर्पयामि शर्करा स्नानान्तपुनः शुद्धो दक्षिणानं सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनाम् मृत्योर्मोक्षीयमामृतात् ओम पंचनद्यः सरस्वती मदीयेन्द्रसोदसः सरस्वती तु पंचदाशो देशे भवत्सरितः भवानी शंकराभ्यां नमः पंचामृत स्नानं समर्पयामि पंचामृत स्नानान्तपुनः शुद्धो दक्षिणानं त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनाम् मृत्योर्मोक्षीयमामृतात् मलयाजल समुद्भूतं चन्द्रागुरु संभवं चन्द्रं देवी देवी स्नानार्थं क्रियतां भवानी शंकराभ्यां नमः गन्धो दक्षिणानं समर्पयामि गन्धो दक्षिणानान्तपुनः शुद्धो दक्षिणानं त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनाम् मृत्योर्मोक्षीयमामृतात् ओम विजन्दनो गवर्धिनो विशल्यो बाणवामुद अनेशन्नसया इखवाबुदश्रीगङ्गदिः भवानी शंकराभ्यां नमः विजयं समर्पयामि जलास्वनियं त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनाम् मृत्योर्मोक्षीयमामृतात् नाना सुगंधि द्रव्ये च चन्द्रं रजनीयुतं ऊर्ध्ववर्तं मया दत्तं स्नानार्थं प्रक्रियतां भवानी शंकराभ्यां नमः ऊर्ध्ववर्तं स्नानं समर्पयामि शुद्धोत्पुनः शुद्धो दक्षिणानं ओम शुद्धबालः सर्वशुद्धबालः मणिबालस्याश्विनः द्वैतः द्वैताक्षोरुणस्थै रुद्राय पशुपतये कर्णायामावलिता रुद्रा नमो रूपाः पार्जन्याः वन्दे देवमुमापति सुरगुरो वन्दे जगत्कारणम् वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पति वन्दे सूर्यशशाङ्कवाणिनयनं वन्दे वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम्